गणपती स्तोत्र. प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं आयुक्कामार्थसिद्धते. प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायक एकादशं गणपति द्वादशं तु गजानन द्वादशे तानि नामानि त्रिसन्ध्यमय पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभोः. विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं. जपेत् गणपति स्तोत्रं षड्भिर्वासय फलं लभेत संवत्सरेण सिद्धिं च लभते नात्र संशया. अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यत् समर्पयेत तस्य विद्यां भवेत् सर्वा गणेशस्य प्रसादतः. इति श्री नारदपुराणे संकष्टनाशनं नामः श्रीगणपतिस्तोत्रं सम्पूर्णम्. गणपतिस्तोत्र. प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं आयुक्कामार्थसिद्धते. प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायक एकादशं गणपति द्वादशं तु गजानन द्वादशे तानि नामानि त्रिसन्ध्यमय पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभोः. विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं. जपेत् गणपति स्तोत्रं षड्भिर्वासय फलं लभेत संवत्सरेण सिद्धिं च लभते नात्र संशया. अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यत् समर्पयेत तस्य विद्यां भवेत् सर्वा गणेशस्य प्रसादतः. इति श्री नारदपुराणे संकष्टनाशनं नामः श्रीगणपतिस्तोत्रं सम्पूर्णम्. गणपतिस्तोत्र. प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं आयुक्कामार्थसिद्धते. प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायक एकादशं गणपति द्वादशं तु गजानन द्वादशे तानि नामानि त्रिसन्ध्यमय पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभोः. विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं. जपेत् गणपति स्तोत्रं षड्भिर्वासय फलं लभेत संवत्सरेण सिद्धिं च लभते नात्र संशया. अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यत् समर्पयेत तस्य विद्यां भवेत् सर्वा गणेशस्य प्रसादतः. इति श्री नारदपुराणे संकष्टनाशनं नामः श्रीगणपतिस्तोत्रं सम्पूर्णम्. गणपतिस्तोत्र. प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं आयुक्कामार्थसिद्धते. प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायक एकादशं गणपति द्वादशं तु गजानन द्वादशे तानि नामानि त्रिसन्ध्यमय पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभोः. विद्यार्थी लभते विद्यां धनार्थी लभते धनं
पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं षड्भिर्वासय फलं लभेत संवत्सरेण सिद्धिं च लभते नात्र संशया अष्टोभ्यो ब्राह्मणेभ्यश्च लिखित्वा यत्समर्पयेत् तस्य विद्यां भवेत् सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणे संकष्टनाशनं नाम श्रीगणपतिस्तोत्रं सम्पूर्णम्। गणपतिस्तोत्र। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेत् नित्यम् आयुक्कामार्थसिद्धते प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायक एकादशं गणपति द्वादशं तु गजानन द्वादशे तानि नामानि त्रिसन्ध्यं पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभोः विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं षड्भिर्वासय फलं लभेत संवत्सरेण सिद्धिं च लभते नात्र संशया अष्टोभ्यो ब्राह्मणेभ्यश्च लिखित्वा यत्समर्पयेत् तस्य विद्यां भवेत् सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणे संकष्टनाशनं नाम श्रीगणपतिस्तोत्रं सम्पूर्णम्। गणपतिस्तोत्र। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेत् नित्यम् आयुक्कामार्थसिद्धते प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायक एकादशं गणपति द्वादशं तु गजानन द्वादशे तानि नामानि त्रिसन्ध्यं पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभोः विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं षड्भिर्वासय फलं लभेत संवत्सरेण सिद्धिं च लभते नात्र संशया अष्टोभ्यो ब्राह्मणेभ्यश्च लिखित्वा यत्समर्पयेत् तस्य विद्यां भवेत् सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणे संकष्टनाशनं नाम श्रीगणपतिस्तोत्रं सम्पूर्णम्। गणपतिस्तोत्र। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेत् नित्यम् आयुक्कामार्थसिद्धते प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायक एकादशं गणपति द्वादशं तु गजानन द्वादशे तानि नामानि त्रिसन्ध्यं पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभोः विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं षड्भिर्वासय फलं लभेत संवत्सरेण सिद्धिं च लभते नात्र संशया अष्टोभ्यो ब्राह्मणेभ्यश्च लिखित्वा यत्समर्पयेत् तस्य विद्यां भवेत् सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणे संकष्टनाशनं नाम श्रीगणपतिस्तोत्रं सम्पूर्णम्। गणपतिस्तोत्र। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेत् नित्यम् आयुक्कामार्थसिद्धते प्रथमं वक्रतुण्डं च
एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायक एकादशं गणपति द्वादशं तु गजानन द्वादशे तानि नामानि त्रिसन्ध्यमय पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभोः विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं षड्भिर्वासय फलं लभेत संवत्सरेण सिद्धिं च लभते नात्र संशया अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यत् समर्पयेत तस्य विद्यां भवेत् सर्वा गणेशस्य प्रसादतः इति श्री नारदपुराणे संकष्टनाशनं नाम श्रीगणपतिस्तोत्रं सम्पूर्णम्। गणपतिस्तोत्र प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन् नित्यम् आयुक्कामार्थसिद्धते प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायक एकादशं गणपति द्वादशं तु गजानन द्वादशे तानि नामानि त्रिसन्ध्यमय पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभोः विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं षड्भिर्वासय फलं लभेत संवत्सरेण सिद्धिं च लभते नात्र संशया अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यत् समर्पयेत तस्य विद्यां भवेत् सर्वा गणेशस्य प्रसादतः इति श्री नारदपुराणे संकष्टनाशनं नाम श्रीगणपतिस्तोत्रं सम्पूर्णम्। गणपतिस्तोत्र प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन् नित्यम् आयुक्कामार्थसिद्धते प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायक एकादशं गणपति द्वादशं तु गजानन द्वादशे तानि नामानि त्रिसन्ध्यमय पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभोः विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् तस्य विद्यां भवेत् सर्वा गणेशस्य प्रसादतः इति श्री नारदपुराणे संकष्टनाशनं नाम श्रीगणपतिस्तोत्रं सम्पूर्णम्। गणपतिस्तोत्र प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन् नित्यम् आयुक्कामार्थसिद्धते प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायक एकादशं गणपति द्वादशं तु गजानन द्वादशे तानि नामानि त्रिसन्ध्यमय पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभोः विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं षड्भिर्वासय फलं लभेत संवत्सरेण सिद्धिं च
लभते नात्र संशया अष्टोभ्यो ब्राह्मणेभ्यश्च लिखित्वा यत्समर्पयेत् तस्य विद्यां भवेत् सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणे संकष्टनाशनं नाम श्रीगणपतिस्तोत्रं सम्पूर्णम्।